सर्वेभ्यः राम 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 सर्वेभ्यः नमस्काराः। पाणिनीय धातुपाठस्य संप्रयोगबोधनम् इत्यस्मिन् सर्वेषां स्वागतम्। अद्य द्वितीयः पाठः। आदौ मङ्गलश्लोकान् पठामः। ॐ येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धूता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अस्तु, गतदिने अस्माभिः धातुपाठस्य संप्रयोगबोधनम् अस्मिन् वर्गे अस्माभिः किं किं चिन्तितम् इति एकवारम् अवलोकयामः। अत्र किं किं पाठ्यते, के विषयाः अत्र चर्चिताः भवन्ति अथवा भविष्यन्ति इति विषये अत्र उक्तमस्ति। प्रक्रमः अस्मिन् वर्गे अथवा कार्यालये कार्यागारे किं किं भवति वर्क्शाप् मध्ये इति तत्सर्वं दृष्टं। पाणिनेः पञ्चकस्य परिचयः, धातुपाठस्य अध्ययनस्य आवश्यकता, धातुपाठस्य स्वरूपं, धातुपाठे उपयुक्ताः संज्ञापरिभाषाः, धातुपाठस्य संप्रयोगस्य बोधनम्। एतत् सर्वमत्र पञ्चसु दिनेषु तत्र एते विषयाः विशदीक्रियन्ते इति तत्र चिन्तितम्। पाणिनेः कालः, पाणिनिना प्रोक्ताः ग्रन्थाः इति विषये अपि तत्र चर्चा कृता अस्ति। अष्टकं धातुपाठश्च गणपाठः तथैव च लिङ्गानुशासनं शिक्षा पाणिनीया अमीक्रमात् इति कृत्वा तत्र अष्टाध्याय्याः रचनां सूत्रकारः कृतवान् अस्ति पाणिनिः। तथैव धातुपाठस्य, गणपाठस्य, लिङ्गानुशासनस्य, पाणिनीयशिक्षा इति एतेषां संरचनां सूत्रकारः कृतवान् अस्ति इति दृष्टम्। तत्र पाणिनीयपञ्चकम् एवमस्ति। अष्टाध्यायी सूत्रपाठः, यत्र प्रायेण सूत्राणां 4,000 विद्यते इति। धातुपाठः एवमेव। अथ च गणपाठः, यत्र गणानां पाठः, शब्दानां, शब्दसमूहानां पाठः एवं। तथैव लिङ्गानुशासनम्, उदाहरणार्थं ऋकारान्तस्य दर्शनं कृतं। ये ऋकारान्ताः शब्दाः भवन्ति तत्र एते शब्दाः स्त्रियां प्रयुज्यन्ते, स्त्रीलिङ्गे प्रयुज्यन्ते इति तद्दृष्टम्। उच्चारणसम्बन्धि शास्त्रमिदं पाणिनीयशिक्षा इति, तदपि पाणिनिना प्रोक्तमेव इति तत्सर्वं तत्र गतदिवसे दृष्टम्। तथैव धातुपाठस्य परिचयः प्रारब्धः आसीत्। तत्र धातुपाठः किमर्थम् अध्येयः इति विषये तत्र चर्चा कृता। सर्वं धातुजमेव। सर्वे शब्दाः धातुना निष्पन्नाः अथवा धातुभ्यः निष्पन्नाः इति केषाञ्चन आचार्याणाम् अभिप्रायः वर्तते इत्यपि दृष्टम्। तथैव धातुपाठस्य स्वरूपं किं, कथमस्ति धातुपाठः, केवलं धातूनां पाठः अस्ति वा, अन्ये च तत्र निर्दिष्टाः सन्ति वा विषयाः इति विषये तत्र एतेषां सर्वेषां तत्र गमनम् आसीत्। अर्थनिर्देशः, अन्त्यवर्णसमाशयः, धातुगणः, धातूनां गुणाः, तस्य परस्मैपदनियमः, इड्व्यवस्था, तथैव च अन्तर्गणाः। प्रमुखाः 10 गणाः सन्ति, परन्तु एकैकस्मिन्नपि गणे केचन अन्तर्गणाः उक्ताः सन्ति। तथापि धातुपाठस्य स्वरूपः एवमस्ति। धातुपाठः इति पुस्तकस्य अथवा इति ग्रन्थस्य इदं स्वरूपम् इति। धातुपाठस्य स्वरूपमपि दृष्टम्। भवाद्यदादि जुहोत्यादिः दिवादिः स्वादिरेव च तुदादिश्च रुधादिश्च तनुक्रियादिचुरादजः इति कृत्वा तत्र गणाः 10 उक्ताः सन्ति।
तत्र मध्ये अन्तर्गणाः अपि सन्ति। ते कति संख्यकाः सन्ति इति चेत् गणानां 30 संख्या वर्तते। तत्र प्रतिधातूनाम् अर्थनिर्देशः किं पाणिनिना प्रोक्तः वा इति चेत् न। गच्छता कालेन भीमसेनाचार्यैः भीमसेनप्रमुखैः वैयाकरणैः अर्थनिर्देशः कृतः। किम् अयम् अर्थनिर्देशः सर्वथा स एव अथवा तस्मिन्नेव अर्थे धातुः प्रयुज्यते इति नियमः अस्ति वा इति चेत् तथा न। प्रायेण अयं धातुः अस्मिन् अर्थे वर्तते इति तत्र अर्थनिर्देशः कृतः। एवम्। अपि च आत्मनेपदं परस्मैपदम् इडादि आगमः इडागमः कुत्र भवन्ति कथं भवन्ति इत्यादिकं तत्र निर्दिष्टमस्ति। तस्य उदाहरणमपि दृष्टं। भूसत्तायामिति तत्र भूभागः अयं धातुः, सत्तायामिति अर्थः। अग्रे धातुपाठे एव कथं भवति व्यवहारः इति चेत् धातवः निर्दिश्यन्ते अर्थेन सह। तदनन्तरम् एकस्य गणस्य समाप्तौ एतादृशं वाक्यमेकं भवति। एधादयः कथ्यन्ताः उदात्ताः अनुदात्तेतः आत्मने भाषाः इत्येवं। तत्र एधादयः इति एधादयः के एध स्पर्ध इति एते धातवः ये सन्ति ते एधादयः इति शब्देन व्यवह्रियन्ते। उदात्ताः अनुदात्तेतः आत्मने भाषाः इति यद् वाक्ये अयम् अपरो भागः वर्तते सः धातोः गुणं प्रदर्शयति। अयं धातोः स्वरूपं किं, कुत्र उदात्तः अस्ति कुत्र अनुदात्तः अस्ति, एवं तस्य उदाहरणार्थम् इदं दृष्टम्। एध इत्यत्र एध इति अवशिष्यते अनुबन्धलोपे कृते। तत्र एकारः उदात्तो भवति। लोपभूतः योऽयम् अकारः धकारोत्तरः सानुनासिकः अकारः स अनुदात्तः, अतः उदात्तः अनुदात्तेत् इति उच्यते। एवमेव अटधातोः योऽयम् अट् इति अवशिष्यते अनुबन्धलोपे कृते। तत्र अनुबन्धः इत्युक्ते इत्संज्ञा। शास्त्रीयव्यवहारः अयम्। अनुबन्धः इति उच्यते। अनुबन्धो नाम इत्संज्ञा इति। इत्संज्ञा कृते अट् इति अवशिष्यते, इत्संज्ञा लोपे कृते अट् इति अवशिष्यते। योऽयम् अवशिष्टः अकारः, तत्र अयम् अकारः टकारात् पूर्वः विद्यमानः, सः उदात्तगुणयुक्तः अस्ति। तथैव योऽयं लुप्तः अकारः इत्संज्ञाभूतः टकारोत्तरः अकारः अनुनासिकः सानुनासिकः, सः अकारः अपि उदात्तः। अतः अयं धातुः उदात्तः उदात्तेत् इति उच्यते। एवं डुपचष् इत्यत्र अनुबन्धलोपे कृते नाम इत्संज्ञा लोपे कृते पच् इति अवशिष्यते। अवशिष्टः योऽयम् अकारः पकारे अकारः सः अनुदात्तः वर्तते। योऽयम् अनुबन्धलोपः जातः अकारस्य चकारोत्तरः सानुनासिकः अकारः सः कीदृशः इति चेत् स्वरितः। अतः स्वरितेत् धातुः अनुदात्तः स्वरितेत्। अयं धातुः पच् धातुः अनुदात्तः स्वरितेत् इति एतत् सर्वं तत्र दृष्टम्। एवं वा? मध्ये इदमपि आगतमासीत्। शसादयः उदात्ताः उदात्तेतः परस्मै भाषाः इत्युक्तं। तदनन्तरं चर्करीतं च इति एकं सूत्रमस्ति धातुपाठे एव। इदं वाक्यं तावत् अदादिगणे दृश्यते। अदादिगणः इति द्वितीयः गणः धातुपाठे अदादिगणः इति। तत्र चर्करीतं च इति सूत्रमिदं। गणसूत्रं गणसूत्रं मध्ये मध्ये आयाति। घटादयो मितः इति संज्ञाविधायकं सूत्रं। घटादिगणः मध्ये आगच्छति भ्वादिगणे एव। तत्र घटादयः धातवः निर्दिष्टाः सन्ति। तस्य अनन्तरं तत्र संज्ञासूत्रमस्ति घटादयो मितः इति सूत्रम्। एते घटादयः ये गणः घटादयः सन्ति धातवः घटादिगणे पठिताः धातवः, तेषां मित् इति संज्ञा भवति। तस्य मितां ह्रस्वः इति सूत्रेण तत्र ह्रस्वविधानमपि भवति अग्रे संज्ञाविधायकं सूत्रम्। एवं च चर्करीतं च
इत्यादिकं तत्र बहूनि सूत्राणि मध्ये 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 धातुपाठस्य मध्ये आयान्ति। धातुनिर्देशः, धातुगुणनिर्देशः एवं तथैव गणसूत्रम् अपि अस्ति। मध्ये मध्ये गणे सूत्रमपि अस्ति। एवमेव धातुपाठस्य मध्ये क्वचित् वृत्त इति शब्दस्य श्रवणं भवति, वृत्त इति पदस्य श्रवणं भवति। वृत्त वृत्त इति, वृत्त इत्युक्ते मध्ये कश्चन अन्तर्गणः आगतः तस्य समाप्तिं सूचयति इति दृष्टम्। अयं धातुः गतौ इति अर्थः, वृत्त इति अन्तर्गणस्य समाप्तिसूचकम् इदम्। अन्तर्गणस्य समाप्तिसूचकम् इत्युक्ते अन्तर्गणस्य आरम्भः कुत्र, तस्य सूचकम् अस्ति वा इति चेत् गणारम्भः, गणारम्भस्य सूचनां तावत् सूत्रकारः अष्टाध्यायीसूत्रेषु करोति। उदाहरणार्थं वचिस्वपि यजादीनां किति इति सूत्रं, यजादि इति पठति। यजादि इति इत्युक्ते तत्र यज् धातुः आदौ यस्य स गणः इत्युक्ते गणस्य आरम्भस्य सूचनां सूत्रकारः सूत्रेषु करोति। परिसमाप्तिम् अथवा गणस्य समाप्तिं सूत्रकारः वृत्त इति पदेन धातुपाठे करोति। अन्तर्गणस्य समाप्तिनिर्देशः, आरम्भनिर्देशः अष्टाध्यायीसूत्रे भवति। एवं च तत्र धातुपाठस्य स्वरूपम् एतावत्पर्यन्तम् अस्माभिः दृष्टम्। एवं वा? ज्वलादिः इति अन्तर्गणः भ्वादिगणे वर्तते। कस अन्ताः धातवः ज्वलादिगणे अन्तर्भवन्ति। वृत्तिशब्देन अन्तर्गणस्य समाप्तिः निर्दिश्यते। एवम् इदानीं गणाः, एते गणाः कथं विभक्ताः इति पश्यन्तु। कथं विभक्ताः अथवा तत्र कति धातवः उक्ताः एतत् सर्वम् अत्र कोष्टके दत्तम्। धातुपाठे आदिमः गणः भ्वादिः इति उच्यते। भ्वादिगणः आदौ पठितः वर्तते। अत्र किमर्थं भ्वादिः इति चेत् अत्र प्रथमो धातुः भू इति, अतः भू आदिः भ्वादिः, भ्वादिगणः इति उच्यते। भू आदिः भ्वादिः, प्रथमो धातुः भू, अतः भ्वादिः। अत्र विकरणप्रत्ययः कः भवति? विकरणप्रत्ययः इत्युक्ते विकरणप्रत्ययस्य विवरणम् अग्रे भविष्यति, परन्तु सामान्यरूपेण वदामि। धातुः अन्ते तिङ् प्रत्ययः, तिङ् प्रत्ययो नाम आख्यातप्रत्ययः, अनयोर्मध्ये कश्चन प्रत्ययः आगच्छति, तस्य नाम विकरणप्रत्ययः इति। भवति अथवा पठति इति वदतः, भवति इति मास्तु, पठति इति वदामः। पठ इति धातुः ति इति प्रत्ययः, तिङ् प्रत्ययः, अनयोर्मध्ये पठति इति स्यात्। पठति इति अकारः कथं, कोऽयम् अकारः इति चेत् विकरणप्रत्ययः अकारः। पठति अनयोर्मध्ये कश्चन विकरणप्रत्ययः आगच्छति, स विकरणप्रत्ययः अत्र निर्दिश्यते। भू आदिगणे भ्वादिगणे तावत् मध्ये विकरणप्रत्ययः कः स्यात् इति चेत् शप् इति स्यात्। शप् इति भवति, मध्ये विकरणप्रत्ययः शप्। अस्मिन् गणे भ्वादिगणे कति धातवः पठिताः इति चेत् 10,000 संख्यकाः धातवः पठिताः। 1010 एते तत्र धातवः भ्वादिगणे पठिताः सन्ति। एतावन्तः धातवः तत्र पठिताः सन्ति। मध्ये अन्तर्गणाः कति सन्ति भ्वादिगणे इति चेत् घटादिः, ज्वलादिः, द्युतादिः, फणादिः, यजादिः, वृतादिः, शिवादिः इति। घटादिः, ज्वलादिः इत्येवं क्रमेण तत्र सूत्रकारः सूत्रेषु, अष्टाध्यायीसूत्रेषु एतेषाम् अन्तर्गणानाम् उपयोगं कृत्वा कार्यं विदधाति। तदनुसारेण अत्र अन्तर्गणाः, अन्तर्गणस्य समाप्तिस्तावत् धातुपाठे एव अस्य गणस्य अन्ते वृत्त इति पदेन भवति। वृत्त इति पदेन भवति। अवगतं वा? अग्रे द्वितीयः गणः कः? अदादिः
अदादिः शब्देनैव ज्ञातुं शक्यते। अद् आदिः अदादिः इति। अदादिः इति गणः। अत्र कः विकरणप्रत्ययः इति चेत् शप् इत्येव विकरणप्रत्ययः, परन्तु तस्य अदर्शनं भवति। अधिप्रभृतिभ्यः शपः इति सूत्रम्। अधिप्रभृतिभ्यः शपः इति सूत्रं, तेन सूत्रेण विहितस्य शप् इति प्रत्ययस्य अदर्शनं भवति। आगतः अयं प्रत्ययः शप् प्रत्ययः विकरणप्रत्ययः, परं सः निवर्तते, अथवा तस्य प्रसक्तिरेव प्रसक्तिसन्दर्भे एव अदर्शनं भवति इत्यपि वक्तुं शक्यते। शपः अदर्शनं भवति। अस्मिन् गणे कति धातवः पठिताः इति चेत् 270 संख्यकाः धातवः पठिताः। 270 संख्यकाः धातवः अथवा परिमिताः धातवः अत्र अदादिगणे पठिताः सन्ति। अदादिगणे कति अन्तर्गणाः सन्ति इति चेत् 2 स्तः। जक्षित्यादयः तदेव रुदादिः। रुधादिः इति कश्चन प्रमुखः गणः एव अस्ति, सः न, अत्र केवल महाप्राणरहितः अल्पप्राणः रुदादिः। रुदश्च पञ्चभ्यः इति सूत्रम् अस्ति। सः अत्र जक्षित्यादयः षट्, रुदश्च पञ्चभ्यः इति जक्षित्यादिः गणः, रुदादिश्च गणः अन्तर्गणः अदादिगणे सूत्रकारः करोति। अग्रे जुहोत्यादिगणः। जुहोत्यादि इति तत्र जुहोति इति हू धातोः लट्लकारस्य रूपम्। हू इति धातुः, हू धातोः लट्लकारे इदं रूपम् आगच्छति। किमिति? जुहोति इति रूपम् आयाति। तस्यैव तथैव निर्देशं करोति जुहोत्यादिः। तत्र विकरणप्रत्ययः कः इति चेत् शप् प्रत्ययः एव विकरणप्रत्ययः, परन्तु तस्य अदर्शनं भवति। अदर्शनं श्लु इति संज्ञया भवति। श्लु इति संज्ञया अदर्शनं भवति। तत्र श्लु प्रत्यये श्लु इति संज्ञया अदर्शनम् इति भवति तर्हि द्विर्वचनं भवति, धातोः द्विर्वचनं भवति, नाम ड्यूलिङ्ग् भवति, द्वित्वं भवति, द्विवारम् उच्चारितं भवति, हु हु इति उच्चारितं भवति। अतः जुहोत्यादि जुहोति इति रूपं तस्य भवति। भवतु। अस्मिन् गणे कति धातवः पठिताः इति चेत् अल्पाः एव। कति? 24 संख्यकाः धातवः। धातूनां 24 एतावन्तः धातवः एव जुहोत्यादिगणे पठिताः। तस्मिन्नपि गणे निजादिः भ्रियादिः इति तत्र 2 अन्तर्गणौ स्तः। तत्र कार्यम् अनुसृत्य अन्तर्गणस्य रचनां किमर्थं करोति, गणस्य रचनां किमर्थं करोति इत्येव पश्यन्तु। गणरूपेण किमर्थं धातवः प्रविभक्ताः, किमर्थं गणेषु भागं करोति इति चेत् कार्यार्थमेव। कार्यमस्ति, अतः गणं करोति। Anything is put into group so that they get the karyam, they get the function. अत्रापि अन्तर्गणानां व्यवस्था अपि किमर्थं, कुतः अन्तर्गणानां व्यवस्था क्रियते, अन्तर्गणेषु धातूनां पाठः क्रियते अथवा अन्तर्गणानां रचनां करोति सूत्रकारः इति चेत् निर्दिष्टकार्यं किमपि अपेक्षितमस्ति। उदाहरणार्थम् अत्रैव यदि वदामि, भ्वादिः इत्यत्र फणादिः इति कश्चन अन्तर्गणः। फणां च सप्तानाम् इति एकं सूत्रमस्ति। लिट्लकारे एतेषां फणादीनां एत्वाभ्यासलोपविषये कश्चन किञ्चित् कार्यमस्ति। एत्व अभ्यासलोपो भवति क्वचित् न भवति इति एवं। तत्र फणादिः फणां च सप्तानाम् इति सूत्रमस्ति। अतः फणादि गणे ये सप्तधातवः सन्ति तेषां सर्वेषां सप्तानामपि धातूनां तत्र समानं कार्यं भवति। तथैव यजादिः, यजादिगणे पठितानां धातूनां कित् प्रत्यये परे सम्प्रसारणं भवति इति अस्ति। अतः सम्प्रसारणार्थं सम्प्रसारणरूपकार्यविधानार्थं यजादिः इति गणं करोति। इत्युक्ते तत्र गणः प्राधान्येन
कार्यार्थं तत्रापि केचन अन्तर्गणाः ये भवन्ति तत्र निर्दिष्टकार्यार्थम् एतदर्थं तत्र गणानां रचनां करोति सूत्रकारः गणेषु धातून् पठति अग्रे दिवादिः दिवादिः शब्दः एव निर्दिशति दिव् इति धातुः आदौ वर्तते सः प्रथमः धातुः तत्र विकरणप्रत्ययः श्यन् इति विकरणप्रत्ययः अत्र कति धातवः पठिताः अस्मिन् गणे इति चेत् 40 संख्यकाः धातवः पठिताः सन्ति तेषु एव पुषादिः रधादिः शमादिः स्वादिः इति एवं कृत्वा तत्र अन्तर्गणाः सन्ति पठिताः सन्ति पुषादि द्युतादि लृदितः परस्मैपदेषु इति एकं सूत्रमस्ति तत्र पुषादिगणे पठितानां धातूनां प्रयोगं कृत्वा तत्र किमपि विशिष्टं कार्यं करोति सूत्रकारः लुङ्लकारे अस्तु एवमेव स्वादिः तत्र सु तत्र षकारः आदौ पठितः धातुपाठं यदि तत्र उद्घाटयन्ति तर्हि आदिमो धातुः शुञ् इति अस्ति शुञ् इति धातुः यद्यपि सु नास्ति परन्तु शुञ् अस्ति परन्तु तस्य षकारस्य सकारादेशः झटिति क्रियते उपदेशावस्थायामेव धात्वादेः शस्सः इति सूत्रम् धातोः आदौ यदि षकारः पठितः चेत् तर्हि तस्य सकारः भवति सकारादेशो भवति अतः सु आदिः स्वादिः अत्र कः विकरणप्रत्ययः श्नु इति विकरणप्रत्ययः स्वादिभ्यश्नुः इति सूत्रमपि कथम् इति पश्यामः स्वादिगणे कति धातवः इति चेत् 34 धातवः 34 संख्यकाः धातवः सन्ति अत्र स्वादिगणे कश्चन अन्तर्गणः नास्ति सर्वे अपि ते धातवः समानं कार्यम् आवहन्ति क्षम्यताम् अग्रे तुदादिः तत्र तुदादिभ्यः शः इति तुद इति धातुः आदौ पठितः तत्र 57 धातवः तत्र तुदादिगणे पठ्यन्ते किरादिः कुटादिः तुम्फादिः मुचादिः इति अन्तर्गणः अस्मिन् गणे भवति रुधादिः तत्र रुधिर् इति धातुः श्नम् इति विकरणप्रत्ययः तत्र 25 संख्यकाः धातवः रुधादिगणे अन्तर्गणः कश्चित् अस्ति भिदादिः इति एवं तनादिः तनादिक्रिम्भ्य उः इति सूत्रेण उ इति प्रत्ययः विधीयते तत्र केवलं 10 धातवः पठिताः सन्ति तनादिषु 10 एव धातवः तत्र पठिताः तनोति इत्यादि तद् अग्रे क्रियादिः चुरादिः क्री धातुः तत्र श्ना इति विकरणप्रत्ययः वादिः लवादिः इति कृत्वा तत्र 2 अन्तर्गणो स्तः अस्मिन्नेव चुरादिः चुरधातुः निच् इति प्रत्ययः मध्ये भवति अयं विकरणप्रत्ययः न अपि च अत्र चुर् इति धातोः अनन्तरं साक्षात् निच् इति प्रत्ययः कश्चन अपरः विधीयते अस्य निजन्तस्य अनन्तरं पुनः शप् विकरणः भवति पुनः शप् इति विकरणप्रत्ययः पुनः आयाति अस्तु तो एवं च आकुस्मीयाः आगर्वीयाः आधृषीयाः काण्यादिः ज्ञपादिः तुजादिः युजादिः एवं कृत्वा तत्र बहवः अन्तर्गणाः पठिताः सन्ति अयं मध्ये तुजादिः इति कश्चन गणः वर्तते अयं तुजादिः इति गणः तावत् आकृतिगणः इति उच्यते आकृतिगणः नाम ये धातवः तत्र पठिताः सन्ति ते एव धातवः तत्कार्यं लभन्ते अथवा तत्र उक्तं कार्यं लभन्ते इति न एतादृशाः ये लोके प्रयोगेषु दृश्यन्ते ते सर्वे अपि अत्र ऊह्याः अस्मिन् गणे तेषाम् अन्तर्भावः कर्तव्यः कर्तव्यः इति एवमस्ति अर्थात् ये धातवः अत्र पठिताः तान् विना अपि
अन्येषु गणेषु वर्तन्ते तेऽपि धातवः अत्र अन्तर्भावयितुं शक्याः। प्रयोगम् अनुसृत्य इत्युक्ते अन्तर्भावयितुं शक्याः इति कृत्वा सर्वेषां तत्र अन्तर्भावः न, सर्वे निजन्तरूपेण प्रयोगः निजन्ताः धातवः भवन्ति इति तथा न। येषां तथा प्रयोगः अस्ति तेषामेव तुजादिषु पाठः कर्तव्यः। दृष्टश्चेत् प्रयोगः तर्हि तत्र तम् अन्तर्भाव्य साधुत्वम् अंगीकार्यम्। अवगतं वा? अत्र या इयं संख्या दत्ता वर्तते 61 सप्तोत्तरचतुश्शतम् इति याः अत्र संख्याः निर्दिष्टाः सन्ति, किम् एतावन्तः एव धातवः तत्र सन्ति संख्यकाः इति चेत् तत्र श्रीभट्टोजीदीक्षितैः विरचिताया सिद्धान्तकौमुदी वर्तते, तदनुसारेण इयं संख्या। धातूनां विषये बहूनाम् आचार्याणाम् अनेकं मतमस्ति। केचन एकं धातुम् अङ्गीकुर्वन्ति, केचन नाङ्गीकुर्वन्ति। तदनुसारेण संख्या व्यत्यस्ता भवितुमर्हति। परन्तु अत्र या संख्या प्रदत्ता वर्तते धातुसंख्या इति कोष्टके, तत् वैयाकरणसिद्धान्तकौमुदी अनुसारेण दत्ता वर्तते। अस्तु, अग्रे धातुपाठानां व्यवस्था। धातुपाठे धातूनां व्यवस्था। इदानीं गणः, गणे कः प्रत्ययः, गणे कति अन्तर्गणाः इत्यादिकं सर्वं दृष्टं खलु। इदानीं सूत्रकारः गणं किं मनसि कृत्वा करोति? महर्षिणा पाणिनिना धातूनां गणशः विभागः कृतः। भ्वादिगणः, अदादिगणः, जुहोत्यादिगणः, तुदादिः, रुधादिः, एवं कृत्वा गणाः कृताः सन्ति खलु। एते गणाः किम् अधिकृत्य अथवा किं निमित्तीकृत्य कृताः, किं दृष्ट्वा कृताः इति पश्यन्तु। पश्यामश्चेत् तत्र गणशब्दः एव सङ्घं द्योतयति। गणः सङ्घः इति। सङ्घः केषां भवति? समानानां भवति। असमानानां सङ्घः न भवति। गणस्तावत् सदृशानां भवति। बालानां समूहः, बालानां गणः, वृद्धानां समूहः, अश्वानां समूहः, गवां समूहः, एवं कृत्वा गणः अस्ति चेत् तर्हि तत्र सादृश्यम् अस्ति इति अर्थः। सादृश्यं च भेदनिबन्धनं भवति। सति भेदे सादृश्यम् इति। इदानीं पश्यन्तु, धातवः कस्मात् चिताः? हौ आर् दीस् धातु सेलेक्टेड्, अथवा कथम् एते धातवः इति निर्णीताः इति चेत् प्रयोगं दृष्ट्वा। एवं वा? गच्छति, गच्छतः, गच्छन्ति, गच्छसि, गच्छतः, गच्छतः, गच्छामि, गच्छावः, गच्छामः इति एवं तत्र गमधातोः रूपाणि दृष्टानि। एवमेव पठति, पठतः, पठन्ति, पठसि, पठतः, पठथ, पठामि, पठावः, पठामः इति कृत्वा पठधातोरपि रूपाणि दृष्टानि। अनयोर्मध्ये साम्यं किम् अस्ति? तीतः अन्ति, सीथः थ, मी वह मः, इदं समानमस्ति। किं भिन्नं? पठ इति भिन्नं, गच्छ इति भिन्नमस्ति। गच्छति, गच्छतः, गच्छन्ति इत्यत्र गच्छ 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 इति भिन्नमस्ति। नाम इदं पठति इत्यस्मात् भिन्नमस्ति, अन्यत् सर्वं समानमस्ति। एवं वा? तीतः अन्ति, सीथः थ, मी वह मः, तत् सर्वं समानमस्ति। अग्रे पठति, पठतः, पठन्ति इति एकं धातुं एकत्र स्थापयामः। अन्यमेकम् उदाहरणं पश्यामः। अस्ति, स्तः, सन्ति, असि, स्थः, स्थ, अस्मि, स्वः, स्मः इति अस्ति। अस्ति, स्तः, सन्ति, असि, स्थः, स्थ, अस्मि, स्वः, स्मः इत्यत्र अकारः न श्रूयते। असति, असतः, असन्ति इति नास्ति। अस्ति, स्तः, सन्ति इति अस्ति। एवं वा? सूत्रकारः किञ्चित् सूक्ष्मदृष्ट्या पश्यति। अत्र अकारः लुप्तः, अन्यत् सर्वं समानमस्ति। अग्रे
तथैव पश्यामश्चेत् तर्हि तत्र मध्ये विकरणप्रत्ययाः ये एव भिन्नाः जायन्ते। अन्यत् सर्वं तीतः अन्ति सीथः थ मी वहमः इति सर्वं समानमस्ति। भिन्नं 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 भिन्नम् अस्ति, अतः तत्र मध्ये विकरणप्रत्ययः भिद्यते, धातुः भिद्यते। अतः धातवः एकजातीयकाः ये केवलम् अकारं प्रत्ययरूपेण विकरणप्रत्ययरूपेण वहन्ति ते एकत्र सङ्घीक्रियन्ते। यत्र अकारः नास्ति तेषां पुनः सङ्घः भवति, तादृशानां धातूनां सङ्घः भवति। अन्ये तथैव षण्विकरणानां, श्नाविकरणानां, ऊविकरणानाम् एवं कृत्वा तत्र विभागं कृत्वा गच्छति। इत्युक्ते सूत्रकारस्य धातुपाठे ये अत्र गणाः निर्दिष्टाः सन्ति, भ्वादिगणः, अदादिगणः, जुहोत्यादिगणः इति, तत्र अस्य व्यवस्थायां कः नियमः आदृतः इति चेत् शप् शन् श्ना इति ये सार्वधातुकप्रत्यये परे विहिताः प्रत्ययाः, विकरणप्रत्ययाः, तान् आदृत्य अत्र धातूनां व्यवस्था क्रियते। महर्षिणा पाणिनिना कथं गणविभागः कृतः इति चेत् येषां धातूनां लट् लोट् लङ् विधिलिङ् लकारेषु नाम सार्वधातुकलकारेषु रूपाणि सदृशानि दृश्यन्ते, एकरूपाणि दृश्यन्ते, ते धातवः एकस्मिन् गणे निर्दिष्टाः सन्ति। अन्येपि लकाराः सन्ति खलु, लृट् लकारः, लुट् लकारः, लृङ् लकारः, आशीर्लिङ् लकारः, लिट् लकारः, एते अन्ये अपि लकाराः सन्ति। परं तत्र सर्वेषां धातूनां तत्र रूपाणि समानानि सन्ति। सर्वेषु गणेषु ये धातवः भवन्ति तेषां लुट् लकारः समानः अस्ति। भूधातोः लुट् लकारः कः? भविता भवितारो भवितारः इति। अस्धातोः लुट् लकारः कः? तत्रापि भविता भवितारो भवितारः। तुदु धातोः लकारः लुट् लकारः कः? तत्रापि तुदिता तुतारो तुतारः अथवा तोदितः इत्यादिकानि रूपाणि भवन्ति। सर्वत्र लुट्लकारे सर्वेषां धातूनां रूपं समानमस्ति, लृट्लकारेपि सर्वेषां धातूनां रूपं समानमस्ति, लृङ्लकारेपि तथैव अस्ति। अतः सूत्रकारः किं चिन्तयति? सादृश्यं भेदनिबन्धनम् इति अस्ति। सति भेदे सादृश्यं, भेदे सति सादृश्यं। कुत्र भेदः, कुत्र सादृश्यं? लृट् लृङ् इत्यादिषु सर्वेषां समानम् अस्ति, अतः तेषां सादृश्ये तत्र सादृश्य परीक्षायां तेषां तत्र अवसरः नास्ति। तर्हि केषां भवति इति चेत् लट् लोट् लङ् विधिलिङ् लकारेषु भिद्यते चेत् रूपाणि, तर्हि तेषां गणः भवति, सूत्रकारः करोति। अवगम्यते वा? सूत्रकारः कथं चिन्तयति? धातूनां गणे एते एव धातवः अस्मिन् गणे पठितव्याः, अन्ये अन्यस्मिन्, अन्ये च अपरस्मिन् इति कथं निर्णयं करोति इति चेत् लट् लोट् लङ् विधिलिङ् लकारेषु नाम सार्वधातुकलकारेषु येषां रूपाणि समानानि भवन्ति, सदृशानि भवन्ति, तेषाम् एकस्मिन् गणे निवेशनं करोति। इत्युक्ते सार्वधातुके परतः अष्टाध्यायी अस्ति चेत् कृपया पश्यन्तु, विकरणप्रत्ययाः द्विविधाः उक्ताः सन्ति। विकरणप्रत्ययानां द्वैविध्यं वर्तते। विकरणप्रत्ययाः केचन सार्वधातुके परे विहिताः भवन्ति। सार्वधातुके यक् इति सूत्रमस्ति, अष्टाध्यायी अस्ति चेत् तृतीयाध्यायस्य प्रथमपादं पश्यन्तु। तत्र प्रायेण संख्या अस्ति चेत्, यदि पुस्तकमस्ति चेत् कृपया 67 सप्तषष्टितमं सूत्रं सार्वधातुके यक् इति सूत्रमस्ति। तस्मिन् प्रकरणे कानिचन सूत्राणि उक्तानि सन्ति। तत्र सर्वत्र सार्वधातुके परतः
धातोः अनन्तरं मध्ये विकरणप्रत्ययाः भवन्ति इति उक्तम्। तत्र सर्वे कर्तरिषप् दिवादिभ्यश्यन् स्वादिभ्यश्नुः तनु तुदादिभ्यश्चः रुधादिभ्यश्नं तनादिकृभ्य उः इत्येवं कृत्वा तत्र क्रादिभ्यश्ना इत्यादीनां प्रत्ययानां विधानं कृतवान् सूत्रकारः। तत्र विकरणप्रत्ययाः किं निमित्तीकृत्य भवन्ति? सार्वधातुकप्रत्ययं निमित्तीकृत्य भवन्ति। एते केचन लट् लोट् लङ् विधिलिङ् लकारेषु परेषु लट् लोट् लङ् विधिलिङ् लकारेषु एतेषां रूपं समानं भवति। भवति, भवतु, भवेत्, अभवत् सर्वं समानं भवति। तदेव पठति, पठतु, पठेत्, अपठत् सर्वं समानं भवति। इदं दृष्ट्वा सूत्रकारः सादृश्यमस्ति, अतः एतेषाम् अन्येषां धातूनाम् अपेक्षया एतेषां सादृश्यमस्ति, अतः एतान् अत्र एकस्मिन् गणे पठति। सार्वधातुकप्रत्यये परे विधीयमानं विकरणप्रत्ययं समाश्रित्य गणविभागः क्रियते इति कश्चित् पृच्छेत्। धातुपाठे भ्वादिगणः किमर्थम्? भ्वादिगणः, अदादिगणः, जुहोत्यादिगणः, तुदादिः, स्वादिः एवं गणः किमर्थः इति चेत् सार्वधातुकप्रत्यये परे नाम सार्वधातुकलकारेषु रूपं समानमस्ति इति कृत्वा तेषां गणः एकत्र सन्निवेशः इति अस्ति। एवं कृत्वा धातूनां व्यवस्थां करोति। गणस्य विभागः एवं कृत्वा कृतः। आर्धधातुकप्रत्ययाः ये सन्ति नाम अथवा लकारम् आश्रित्य विहिताः केचन विकरणप्रत्ययाः सन्ति। उदाहरणार्थं च्लिलुङि, च्लेः सिच् इति सूत्रम्। लुङ्लकारे परे सिच् इति प्रत्ययः भवति। अयं लकारम् आश्रित्य प्रत्ययः विधीयते, सार्वधातुकप्रत्ययम् आश्रित्य न, लकारम् आश्रित्य। तथैव स्यतासि लृ लुटोः इति सूत्रम्। लुट् प्रत्यये परे, दुट्लकारे परे तास् इति प्रत्ययः भवति। तथैव लृट् लकारे परे स्य इति प्रत्ययो भवति, लृङ् लकारे परे स्य इति प्रत्ययो भवति इति। तत्र लकारम् आश्रित्य यदि विकरणप्रत्ययः भवति तर्हि तमाश्रित्य गणविभागः नास्ति। तर्हि सार्वधातुके परे शप्, सार्वधातुके परे श्यन्, सार्वधातुके परे श्ना, सार्वधातुके परे उ इत्येवं तत्र नियमः अस्ति चेत् तर्हि एते गणरूपेण विभक्ताः सन्ति। अतः गणव्यवस्था सार्वधातुकलकारेषु समानं रूपम् आधृत्य क्रियते। इदानीम् अस्तु, तर्हि गणः कथं भवति इति ज्ञातम्। भ्वादिगणः किमर्थः, अदादिगणः किमर्थः इति गणः एवमस्ति इत्युक्ते तत्र सार्वधातुकलकारेषु रूपं समानमस्ति इति दृष्ट्वा सूत्रकारः कृतवान् अस्ति इति ज्ञातुं शक्यते। अस्तु, तर्हि परम् अयं क्रमः अस्ति खलु, भ्वाद्यदादि, जुहोत्यादिः, दिवादिः, स्वादिरेव च इत्येवं क्रमः अस्ति खलु। भ्वादिगणः द्वितीयः, अदादिगणः तृतीयः, जुहोत्यादिगणः, एवं रूपेण योऽयं क्रमः आश्रियते तस्य किं प्रमाणम् अथवा तस्य क्रमस्य कारणं किम् इति पश्यामश्चेत् सूत्रकारः पश्यति, प्रयोगं पश्यति सर्वत्र। सर्वत्र क्रियापदानां प्रयोगं पश्यति। सूत्रकारः किं पश्यति तत्र पाणिनिः? शब्दविकरणप्रत्यययुक्ताः धातवः अधिकाः सन्ति लोके। सर्वत्र अकारः मध्ये प्रयुक्तः बहुत्र दृश्यते। अत्यधिकाः धातवः तत्र भ्वादिगणे सन्ति। अतः बाहुल्यं यस्य अस्ति तस्य प्रयोगः पूर्वं करोतु। शब्दविकरणप्रत्ययाः, शब्दविकरणप्रत्यययुक्ताः ये धातवः तेषामेव बाहुल्येन प्रयोगदर्शनात् तेषाम् आदौ निवेशः करोतु। भ्वादिगणः आदौ प्रयुक्तः किमर्थं? लोकप्रयोगाधिक्यात्, लोके एतेषां प्रयोगाणाम् आधिक्यमस्ति इति कारणेन आदौ सूत्रकारः भ्वादिगणं निर्दिशति, भ्वादिगणम् आदौ पठति। तदनन्तरं तत्रापि भ्वादिगणे कथं पाठः करोति सूत्रकारः?
भू इति धातुः अस्ति। अयं भू धातुः मङ्गलार्थकः इति अस्ति, परब्रह्मवाचकः इति। ओम भूः भुवः सुवः इति कृत्वा तत्र महाव्याहृतिषु अपि अस्य परिगणना क्रियते। अतः भूशब्दः मङ्गलवाचकः। अतः मङ्गलः मङ्गलवाचकं पदम् अथवा मङ्गलवाचको धातुः आदौ स्यात्। इत्युक्ते मङ्गलप्रतिरूपकः। मङ्गलम् इति अर्थः न, भूधातोः अर्थः सत्ता इति। परं भू इति अयं धातुः अथवा इयं श्रुतिः अथवा अयं ध्वनिः तावत् मङ्गलार्थकः अपि क्वचित् दृश्यते, परब्रह्मवाचकः। अतः तादृशः अयम् इति कृत्वा मङ्गलम् अपि सूचयितुं शक्यते। तद्वत् भूधातोः अपि निर्देशः क्रियते। भू इति आदौ धातोः भूधातोः निर्देशः क्रियते। तदनन्तरं ये तवर्गीयान्ताः कवर्गीयान्ताः चवर्गीयान्ताः टवर्गीयान्ताः पवर्गीयान्ताः इति कृत्वा तत्र अवर्गीयव्यञ्जनान्ताः च इति कृत्वा तत्र धातवः क्रमात् निर्दिश्यन्ते। तत्र आदौ भूधातुः परस्मैपदी अस्ति। लोके पश्यन्तु, ये धातवः सन्ति तत्र पदद्वयम् एवं आत्मनेपदं परस्मैपदम् इति। तत्र शुद्धानां धातूनां नाम कर्तरि प्रयुक्तानां धातूनां बाहुल्येन परस्मैपदमेव अस्ति। यदि कश्चित् पृच्छेत् संस्कृतभाषायां परस्मैपदधातवः परस्मैपदे आत्मनेपदे च कति धातवः सन्ति इति चेत् आधिक्येन परस्मैपदी धातवः परस्मैपदिनः एव सन्ति। तदपेक्षया परस्मैपदापेक्षया आत्मनेपदी धातवः आत्मनेपदिनः अल्पीयांसः। यदि कारकं व्यत्ययम् अथवा कारकव्यत्यासे अथवा कर्तरि प्रयोगः नास्ति, कर्मणि प्रयोगः, भावे प्रयोगः इत्यादिकमस्ति चेत् तर्हि तत्र आत्मनेपदं भवति। तथा स्वरूपतः धातुः कर्ता धातुना क्रियावाचकेन धातुना यदि कर्ता संयुक्तो भवति तर्हि कर्तरिप्रयोगे आधिक्येन तावत् परस्मैपदीनां प्रयोगः अस्ति। अतः शेषात् कर्तरि परस्मैपदम् इति सर्वान् शेषकुक्षौ पठति सूत्रकारः। एवमस्ति नियमः। अस्तु, भूधातोः अथवा भ्वादिगणे भूधातोः पाठः तावत् आदौ मङ्गलार्थकः। तथा च परस्मैपदी धातुः अयम् आदौ पठितः किं सूचयति? बहवः अत्र धातवः परस्मैपदिनः सन्ति इति सूचयितुमपि। अग्रे द्वितीयः अदादिगणः एव किमर्थः? जुहोत्यादिः कुतो न इति चेत् तत्र लोके अदादिगणे ये धातवः सन्ति तत्र भ्वादिगणात् अदादिगणः कथं विशिष्टः अस्ति इति चेत् सर्वं समानमस्ति, परं तत्र अकारस्य श्रवणं न भवति। एवं वा? अकारस्य श्रवणं विना अन्यत् सर्वं समानमस्ति। अतः द्वितीयगणे अकारं नाम अदादिगणं पठति। शब्दविकरणप्रत्ययस्य लोपः भवति। लोपे कृते अन्यत् किमपि कार्यं नास्ति, लोपप्रयुक्तं कार्यं किमपि नास्ति। धातुः तथैव तिष्ठति, आख्यातप्रत्ययोपि अन्ते भवति। धातुः आख्यातप्रत्ययश्च इति एतावदेव अस्ति। अदर्शनं जातम् इति कृत्वा अन्यत् किमपि कार्यम् अत्र न प्रवृत्तम्। There is no other karyam due to the lopa. It is only the adarshanam, the absence of the vikarana pratyaya. एतावदेव विशेषः भ्वादिगणात् अदादिगणस्य। अतः अदादिगणं द्वितीयं पठति। जुहोत्यादिगणः किमर्थः तृतीयः इति चेत् अत्र लोपः अस्ति, अदर्शनमस्ति। The absence of shab is visible at the same time. तथैव तत्र धातोः रूपपरिवर्तनमपि जातमस्ति। धातुः द्विरुक्तं भवति। भ्वादि अदादि जुहोत्यादि एतेषु साम्यं वैषम्यम् उभयं दर्शयति सूत्रकारः। भ्वादिगणे मध्ये अकारः श्रूयते, अदादिगणे अकारः न श्रूयते,
धातु मध्ये कोऽपि विकारः नास्ति। तृतीये जुहोत्यादिगणे अकारः न श्रूयते, परन्तु तथैव धातोः द्विर्वचनं भवति, द्वित्वं च भवति इति कृत्वा तत्र सूत्रकारः क्रमात् पश्यति। अतः भ्वादिगणम् आदौ, अदादिगणं द्वितीये, जुहोत्यादिगणं तृतीये स्थापयति। शब्विकरणस्य प्रत्ययस्य लोपे श्लौ इति अदर्शने कृते येषां धातूनाम् अन्तिमरूपे परिवर्तनं स्यात् ते तृतीये निर्दिष्टाः, तृतीये गणे निर्दिष्टाः सन्ति। तदनन्तरं ये सन्ति धातवः अन्येषां गणानां प्रायः यथेष्टं निर्देशः कृतः। तत्र कोऽपि अन्येषां विकरणप्रत्ययानां भेदः अस्ति इति कारणेन यथा तत्र तेन साधु इति मतं तथैव निर्देशं करोति। षण्विकरणकं भ्वादिः अदादिः जुहोत्यादिः अत्र क्रमः सम्यक् दृश्यते। अनन्तरं ये गणाः सन्ति तेषां मध्ये महान् आग्रहः अस्ति सूत्रकारस्य इति न अवलोकयितुं शक्नुमः वयम्। अतः एतेषां गणपाठः गणेषु एतेषां धातूनां प्रविभागः एवं कृतः वर्तते। उदाहरणमेकं पश्यन्तु। पठति, भवति, एधते, सहते इत्यत्र आख्यातप्रत्ययाः एते, विकरणप्रत्ययः अ अ अ अ अ इति अतः समानमस्ति। पठति, भवति पठति, लिखति, हसति इति परस्मैपदिनः, एधते, सहते, स्पर्धते, जिघ्रते इत्यादिषु सर्वत्र अन्यत् सर्वं समानमस्ति। धातुमात्रं विशिष्यते। अतः एतादृशानां धातूनां येषां सार्वधातुकलकारेषु इत्युक्ते लट् लोट् लङ् विधिलिङ् इति लकारेषु रूपं समानमस्ति इति दृष्ट्वा भ्वादिगणे एतेषां पाठं करोति। अदादिगणे अपि तथैव। अद् इति धातुः अनन्तरं ति इति प्रत्ययः, मध्ये शप् इति प्रत्ययः आगतः, परं तस्य अदर्शनं जातम्। अद् ति अत्ति इति रूपं जातम्। कोऽपि विकारः नास्ति, अकारः आगतः, स लुप्तः, एतावदेव। तथैव अस्ति, अस्ति इत्यत्रापि अस् अस् तथा च ति मध्ये विकरणप्रत्ययः आगतः, स च पुनः लुप्तः, अस्ति। जुहोति, अत्र हु इति धातुः, ति इति प्रत्ययः, अकारः आगतः, विकरणः, तस्य अदर्शनं जातं, श्लु इति वचनं, जुहोत्यादिभ्यः श्लुः इति। अतः हु हु इति द्विर्वचनं जायते। द्वितीयस्य हु इत्यस्य गुणः जायते हो इति, जुहोति। भी भी इति द्विर्वचनं जायते, बिभेति। अत्र सर्वत्र विकरणप्रत्ययः अकारः अस्ति। आदिमे गणे विकारः न भवति तस्य। द्वितीये गणे केवलम् अकारस्य अदर्शनरूपं विकारं पश्यामः। तृतीये गणे अदर्शनं तथैव धातोः विकारः च, धातोः द्विर्वचनरूपं परिवर्तनम्। एतद् दृष्ट्वा सूत्रकारः न किमपि परिवर्तनमस्ति आदिमगणे, किञ्चित् परिवर्तनं द्वितीयगणे, प्रत्ययेऽपि परिवर्तनं, धातोः अपि परिवर्तनं जातम्, अतः तृतीयगणम्। एवं कृत्वा तत्र व्यवस्थां कल्पितवान्। अग्रे ये गणाः सन्ति, दिवादिः, स्वादिः, तुदादिः, रुधादिः, तनादिः, क्रियादिः, चुरादिश्च, एतेषां सर्वेषां गणानां तावत् विकरणप्रत्ययं दृष्ट्वा तत्र नियमान् करोति। तत्र महान् आग्रहः सूत्रकारस्य अस्ति इति अवगन्तुं न शक्यते। दिवादिरेव किमर्थं, दिवादिः स्वादेः पूर्वं किमर्थं, स्वादिः तुदादेः पूर्वं किमर्थम्, अत्र महान् हेतुः अथवा महत् कारणं किमपि अस्ति इति अवलोकयितुं न शक्नुमः। अस्तु, अत्र मुख्याः संज्ञाः परिभाषाः च धातुपाठः इति दृष्टं खलु। इदानीम् एतावत्पर्यन्तं किं किम् अधीतम् अस्माभिः? गणशः भागं करोति, गणभागे तत्र विकरणप्रत्ययाः तत्र हेतुभूताः भवन्ति, विकरणप्रत्ययम् आश्रित्य तत्र गणस्य प्रविभागं करोति इति सर्वं दृष्टम् अस्माभिः। मुख्याः संज्ञाः परिभाषाः च सन्ति अत्र। तिङन्तम् इति अस्ति। तिङन्तम् इति प्रयोगः
तिङन्तं नाम क्रियापदं। क्रियापदे किं किं भवति? धातुर्भवति। धातुना सह किं किं भवति? तथैव धातुना सह विकरणप्रत्ययः भवति। केवलं धातुविकरणप्रत्ययो भवतः वा इति चेत् न। तेनैव सह आख्यातप्रत्ययः। आख्यातप्रत्ययो नाम ति, तः, अन्ति, सीथः, थ, मे, वह, मः इति परस्मैपदसंज्ञकाः, एवमेव आत्मनेपदसंज्ञकाः, एते आख्यातप्रत्ययाः इति उच्यन्ते। तिङन्तं, तिङ् यस्य अन्ते तत् तिङन्तं। तिङन्तं नाम क्रियापदम्। यत् लोके क्रियापदं नामपदम् इति प्रविभक्तमस्ति, उपयुज्यते लोके, तत्र क्रियापदम् इति यदस्ति तस्यैव शास्त्रे तिङन्तम् इति व्यवहारः अस्ति। सामान्येन लोके क्रियापदमिदं नामपदमिदम् इति व्यवहारः भवति। शास्त्रीयं व्यवहारं, शास्त्रीयः व्यवहारः कथं भवति तस्य इति चेत् तिङन्तं सुबन्तम् इति व्यवहारः क्रियते। सुबन्तं तिङन्तम् इति आभ्यां व्यवहारः आख्यातस्य नामपदस्य च भवति। आख्यातप्रत्ययाः इति उच्यते। आख्यातप्रत्ययः इति निर्दिष्टमस्ति। आख्यातप्रत्ययाः के? परस्मैपदसंज्ञकाः तिप् तस् झि सिप् थस्थ मिप् वस्मस्, एते आख्यातप्रत्ययाः परस्मैपदसंज्ञकाः। एवमेव त आतां झ थास् आथां ध्वम् इट् वहि महिङ् इति एते आत्मनेपदसंज्ञकाः आख्यातप्रत्ययाः। अवगतं वा? एते सर्वेषु लकारेषु दृश्यन्ते। तिप्तस्थि सिप्तस्थ इति दशसु लकारेषु लट् लोट् लङ् विधिलिङ् लिट् लृट् लोट् सर्वत्र एतेषां तिप्तस्थि इत्यादीनां ता आतां झ इत्यादीनां प्रयोगः भवति। अतः एतेषाम् आख्यातप्रत्ययाः तिङ् प्रत्ययाः इति उच्यन्ते। तथैव धातुः नाम पूर्वस्मिन् तावत् पश्यन्तु। अत्र विकरणप्रत्ययाः के इति अथवा आख्यातप्रत्ययाः के इति दृष्टम्। विकरणप्रत्ययाः अपि दृष्टाः पूर्वं शन् शप् इत्यादयः। धातुः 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 इति एतावत्पर्यन्तम् उच्यते खलु। कोऽयं धातुः नाम इति जिज्ञासायाम् उच्यते। अयं धातुः भूवादयो धातवः इति। भूवादयो धातवः इत्युक्ते भूप्रभृतयः वा सदृशाः धातुसंज्ञकाः भवन्ति इति अष्टाध्यायीसूत्रस्य इदं सूत्रम्। अष्टाध्यायीसूत्रपाठे प्रथमाध्यायस्य तृतीयपादस्य आदिमं सूत्रं, प्रथमं सूत्रं भूवादयो धातवः इति सूत्रम्। भूवादयो नाम भूप्रभृतयः, भू आदिः येषां भूप्रभृतयः, तथैव वा सदृशाः, भू आदिश्च वा आदिश्च भूवादयः। अत्र भू आदयः इत्युक्ते भू धातुः आदिः येषां, प्रथमः येषां। वा आदयः इत्युक्ते वा सदृशाः। भूप्रभृतयः, भू एध स्पर्ध इत्यादयः, वा सदृशाः क्रियावाचकाः। एवं किमर्थं करोति सूत्रकारः सूत्ररचनां? भ्वादयो धातवः इति किमर्थं न इति चेत्, यदि भवन्तः स्मरन्ति धातुपाठस्य स्वरूपं यदा अस्माभिः दृष्टं, तत्र मध्ये मध्ये वाक्यानि सन्ति। एधादयः कथ्यन्ताः, उदात्ताः अनुदात्तेतः इति। यदि भ्वादयः धातवः इति सूत्रं स्यात्, भू आदिः येषां केषाम्? एध स्पर्ध गाधृ एवं एतेषां, तथैव मध्ये मध्ये वाक्यानि सन्ति, तेषामपि धातुसंज्ञा स्यात्। वाक्यानामपि धातुसंज्ञा। मध्ये गणसूत्रं दृष्टं, चर्करीतं च इति गणसूत्रं, तस्य सूत्रस्यापि धातुसंज्ञा स्यात्। तथैव वृत्त इति पदम् अन्तर्गणस्य समाप्तिसूचकं पदं वृत्त इति, तस्य वृत्त इत्यस्यापि धातुसंज्ञा स्यात्। तद् नापेक्षते। वाक्यानां सूत्राणां गणस्य अन्तिम समाप्तिसूचकानां पदानाम् एतेषामपि धातुसंज्ञा नेष्यते। अतः सूत्रकारः किं करोति? भू आदीनां वा सदृशानां, वा इत्युक्ते वा गतिगन्धनयोः इति धातुः, वा इति धातुः,
धातुः इत्युक्ते क्रियावाचकं वाति गन्धो वाति वा इत्युक्ते गमनम् अस्ति इति क्रिया अस्ति इति अस्ति क्रियावाचकानामेव भूसदृशानां भूप्रभृतीनां क्रियासदृशानां क्रियावाचकानामेव धातुसंज्ञा इष्यते इदानीं वृत् एधादयः कथ्यन्तः उदात्तः अनुदात्तेतः इति वाक्यस्य समाप्तिसूचकस्य वृत् इति पदस्य चर्करितं च इति सूत्रस्य क्रियावाचकत्वं नास्ति यद्यपि एते भ्वादयः परन्तु क्रियावाचिनः न सन्ति इति कारणेन तान् विहाय केवलं ये शुद्ध क्रियावाचिनः सन्ति केवलाः क्रियावाचिनः ये सन्ति तेषामेव धातुसंज्ञा भवति वासदृशाः एतेषां धातुसंज्ञा भवति इति अवगतं वा आख्यातप्रत्ययाः विकरणप्रत्ययाः धातुः धातोः शुद्धस्य केवलस्य धातोः प्रयोगः न भवति धातुना सह आख्यातप्रत्ययस्य विकरणप्रत्ययसहितस्य आख्यातप्रत्ययस्य प्रयोगः कर्तव्यः भवति भवतु अत्र कक्षामहं परिसमापयामि समयः अत्यल्पः वर्तते प्रष्टव्यं किमपि अस्ति चेत् एतत् सम्बद्धं व्याकरणशास्त्रसम्बद्धं न अत्र पाठसम्बद्धं यदि प्रश्नाः सन्ति तर्हि प्रष्टुमर्हन्ति तत्र समयं दृष्ट्वा पृच्छन्तु प्रष्टव्यं किं किमस्ति कृपया पृच्छन्तु अवकाशं ददामि शारदामूर्तिः सार्वधातुकलकारः भिन्नलकारः कः व्यत्यासः सार्वधातुकलकारः आर्धधातुकलकारः इति कृत्वा भेदः वर्तते आर्धधातुकलकारः अपरः सार्वधातुकलकारः इति आर्धधातुकलकारः सः इदानीं लोके प्राधान्येन व्यवह्रियते यत्र विकरणप्रत्ययः आर्धधातुकसंज्ञको भवति सः इत्युक्ते उदाहरणार्थं स्य गमिष्यति पठिष्यति तत्र स्य इति विकरणप्रत्ययः अस्ति तस्य विकरणप्रत्ययस्य सार्वधातुकसंज्ञा नास्ति येषां विकरणप्रत्ययः सार्वधातुकः अस्ति चेत् लकारः सार्वधातुकः विकरणप्रत्ययः आर्धधातुकसंज्ञकः अस्ति चेत् लकारः एव आर्धधातुकः इति व्यवहारः अवगतं वा अवगतं महोदय उमा नमस्कारः महोदय श्रूयते वा श्रूयते अत्र चुरादिगणे आकुस्मात् आत्मनेपदिनः आकुस्मात् कुस्मधातु पर्यन्तम् इति ज्ञायते किन्तु कुतः आरभ्य इति कथं ज्ञायते आकुस्मात् आत्मनेपदिनः पर्यन्तम् आकुस्मात् इति किन्तु प्रथमधातुकः भवेत् तत्र प्रथमकः तत्रैव निर्दिष्टः अस्ति आदौ गणस्य आरम्भे तत्तु गणसूत्रेण न इदम् आकुस्मात् इदमेव आरम्भसूचकम् आकुस्मीयाः इत्युक्तम् इतः आरभ्य कुस्मपर्यन्तम् अस्तु गणसूत्रं कुत्र निर्दिष्टं तत्र अस्तु क्वचित् सूत्रकारः किं करोति गणस्य आरम्भसूचनम् अष्टाध्यायीसूत्रेषु करोति परन्तु आकुस्मीयाः इत्यत्र तावत् तदेव आदिमं गणसूत्रम् आकुस्मीयाः इति कुस्मधातुपर्यन्तं मध्ये इतः आरभ्य कुस्मधातुपर्यन्तं सर्वे परस्मैपदिनः एव केवलम् अस्तु धन्यवादः अपि च धातोः विद्यमानस्वरः प्रक्रियायामपि आगच्छति वा आगच्छति तस्यापि अग्रे भवति अस्तु धन्यवादः जयराम महाभागः नमस्ते आचार्य नमो नमः गतपाठे भवता तत्र उक्तम् एध धातौ ध शब्दः अनुदात्तसहित शब्दः अस्ति इति परन्तु अट इति धातौ तु ट शब्दः उदात्तसहितः इति उक्तं तत्र किञ्चित् नियमः अत्र अस्ति वा पाणिनिशिक्षायाम् अस्ति किम् पाणिनीय धातुपाठे सूत्रकारः
कार्यम् अनुसृत्य स्वरं तत्र निर्दिशति। अस्य धातोः किं किं कार्यम् अपेक्षितमस्ति तत्सर्वं मनसि निधाय तत्र अनुबन्धेषु नाम इत्संज्ञकेषु स्वरं योजयति, अमुं गुणं तत्र योजयति। उदाहरणार्थम् अनुदात्तेत् भवति चेत् अनुदात्तसंज्ञकः स्वरः अनात्तगुणः यदि इत्संज्ञको भवति तर्हि आत्मनेपदं भवति। उदात्तः इत्संज्ञकः भवति चेत् तर्हि अनुदात्तेत् नास्ति इति कारणेन परस्मैपदी भवति। एतत् सर्वम् अग्रे तस्य तत्र इतोपि आगामिषु कक्षेषु नाम कक्षासु तत्र अस्य विषये इतोपि विवरणं दीयते। आचार्य तत्तु मया अवगतं यत्र परस्मैपदं भवति आत्मनेपदं भवति इत्यादि, किन्तु कुतः तत्र एध इति शब्दस्य ध इति शब्दः अनुदात्तः अस्ति, अपि च अट इति शब्दे वाक्यमस्ति खलु, पश्यन्तु, एधादजः उदात्ताः अनुदात्तेतः इति अस्ति। सम्यक् वाक्यमपि पाणिनिना एव प्रणीतमस्ति। सः सूचयति अत्र अनुबन्धम् अथवा इत्संज्ञा यस्य अस्ति तत्र इत्संज्ञा कस्य भवति, उदात्तस्य भवति वा अनुदात्तस्य अस्ति वा स्वरितस्य अस्ति वा इति सर्वं तत् सः एव सूचयति। धातुपाठे एव सूचितमस्ति। अस्माभिः निर्णीयं नास्ति। यदि धातुपाठम् उद्घाटयन्ति, यदि कश्चित् धातुः मध्ये दृश्यते, इख इति धातुः दृष्टः, इख धातुः गत्यर्थकः अस्ति इति दृष्टः, अग्रे अयं परस्मैपदी वा आत्मनेपदी वा न ज्ञातः, तस्य गणस्य अन्ते इदं वाक्यं भवति। एतद् आरभ्य एतत् पर्यन्तम् एते धातवः ये सन्ति ते उदात्तेतः अथवा अनुदात्तेतः स्वरितेतः इति। तद् वाक्यं दृष्ट्वा निर्णेतुं शक्यते। अरे यदि अनुदात्तेत अस्ति तर्हि एते मध्ये ये पठिताः धातवः सर्वे आत्मनेपदिनः, अस्मिन् गणे पठिताः यदि उदात्तेतः इति लिखितमस्ति तर्हि एते परस्मैपदिनः इति। अभ्यासयामि, अभ्यासार्थम् एतत् सर्वम् आगच्छति अग्रे। धन्यवादः। धन्यवादः। स्वामिनाथन् महाभागः। Can you hear me? हाँ। Of course, I missed your class in the beginning because of schedule conflict. One question along the same with Atmanepadi, Parasmepadi. When there is a Ubhayapadi, what will be the swara? Will it be Swarita swara or Swarita swaras? Swaritetaha. It will be mentioned at the end of the Gana as Swaritetaha. Ete Swaritetaha. Okay. Now, and coming to the Akhyata Pratyayaha, you mentioned these are there in all lakaras. However, the Vikarana Pratyayaha are not used in certain lakaras, correct? True. So, like in lit lakara and all this. So, okay. Vikarana Pratyayaha na upayujanti. No used. Okay. Is there a difference between that and Ardha Dhatakam and Sarva Dhatakam? There are two ways of seeing Ardha Dhatukas. We'll do it in the Akhyata session. It's still early days. Akhyata Pratyayana विषये अग्रे अस्ति. तत्र तं कुर्मः. Okay. धन्यवादः. Thank you. धन्यवादः. अस्तु, अन्येषां बहूनामपि प्रश्नाः सन्ति, परन्तु समयाभावात् केषाञ्चन एव। यदि प्रष्टव्यं यत्किमपि अस्ति तर्हि अत्र कृपया लिखन्तु। sanskritfromhome@vyomalabs.in अत्र ईमेल् कृत्वा प्रश्नान् प्रेषयन्तु। सर्वेषां तावत् उत्तरं प्रदास्यते। कृपया तत्र सङ्कोचं मा भवतु। यावत्पर्यन्तं प्रश्नाः न पृच्छन्ते तर्हि तावत्पर्यन्तं ज्ञानं न भवति। अतः प्रष्टव्यमेव। यद्यदस्ति तत् तत्र अरे इदं तावत् अत्यन्तं लघु अस्ति अथवा महान् प्रौढः प्रश्नः नास्ति तथा मा चिन्तयन्तु। यत्किमपि अस्ति कृपया पृच्छन्तु। अत्र sanskritfromhome@vyomalabs.in अत्र कृपया प्रेषयन्तु। सर्वेषाम् उत्तरं दीयते। धन्यवादाः। धन्यवादाः। धन्यवादाः।